प्रार्थनां वदेत्। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः पुनरेकवारं। तर्हि कक्षायाः आरम्भं कुर्मः। वयं गतकक्षायां विसर्गसन्धिविषये दृष्टवन्तः। स्थूलतया दृष्टवन्तः विसर्गसन्धिः कदा भवति, तत्र कीदृशाः प्रसङ्गाः भवेयुः इत्यस्य विषये स्थूलतया वयं पठितवन्तः। मम चिन्तनमस्ति तं विषयम् एकवारं पुनरेकवारं दृष्ट्वा भगवद्गीतायाः कांश्चन श्लोकान् दृष्ट्वा तत्र सन्धयः कुत्र भवन्ति, कथं भवन्ति इत्यस्य सरावं कुर्मः। अनन्तरं विसर्गसन्धिविषयस्य सूत्राणि अद्य तु प्रायः न भवेत्, अग्रिमायां कक्षायां पठेम इति चिन्तनं मम। तस्मात् पूर्वं विद्यामहोदया तथैव युबि महोदयेन एकायां पत्रिकायां सूत्राणि रचितानि सन्ति। तस्य विषये अग्रे किं कुर्मः इत्यस्य विषये काश्चन चर्चा यदि कुर्मः चेत् उत्तमम् इति मन्ये। तर्हि तत्र एकवारं कुत्र अस्ति सः पत्रिका द्रक्ष्यामि, एकनिमिषम्। तैः प्रेषितमस्ति पूर्वमेव। एतदेव प्रायः चाट् मध्ये प्राप्तवान्। चाट् मध्ये अपि अस्ति वा, लिङ्क् अस्ति वा? अपि गूगल् मीट् मध्ये न लिङ्क् नास्ति, ईमेल् मध्ये एव प्रेषितम्। आमामाम्, एकवारं मम जयकृष्ण महोदय इदानीं चाट् विण्डो मध्ये प्रेषितवान् लिङ्क्। अस्तु अस्तु, लिङ्क् अपि प्रेषितवान् वा? आम्, उत्तमम्। तर्हि तस्मात् पूर्वं मम स्क्रीन् शेर् करोमि, एकनिमिषम्। दृश्यते वा? आं महोदय। अस्तु, उत्तमं। तर्हि अत्र किमस्ति अत्र इत्युक्ते एतदेव पत्रिका, एषा एव पत्रिका खलु युबि महोदय, विद्यामहोदय? आम्, अग्रिमे अस्ति युबि महोदयस्य पत्रम् अपि तत्र सङ्ग्रहणं कृतवती। सङ्ग्रहणमस्ति, आम्, किन्तु संलग्न अस्ति, किन्तु संयुक्तः नास्ति। इत्युक्ते उट्टङ्कनं न कृतवान्। न, तर्हि तत्र अत्र उदाहरणार्थम् अत्र व्यञ्जनसन्धिः, श्चुत्वसन्धिः, श्चुत्वसन्धिः इति अत्र उक्तमस्ति भवत्या। तथैव युबि महोदयेन यत् सङ्कलितमस्ति जस्त्वसन्धिः, चर्त्वसन्धिः, तद् भिन्नरूपेण अत्र उक्तमस्ति। विस्ताररूपेण प्रायः सः दत्तम्। अहं तु केवलं सूत्राणि एव तत्र दत्तानि। सत्यं सत्यं। तर्हि मम चिन्तनमस्ति किं कुर्मः इत्युक्ते एकां नूतनाम् एव पत्रिकायाम् अहं दर्शयामि मम विचारः किम् इति, भवन्तः सूचयन्तु। अत्र उदाहरणार्थं जस्त्वसन्धिः नो चेत् चर्त्वसन्धिः, श्चुत्वसन्धिः इति द्रक्ष्यामः उदाहरणार्थम्। अत्र श्चुत्वसन्धिः अस्ति। श्चुत्वसन्धिविषये अत्र किं
कस्य उल्लेखनम् अत्र कुर्मः इति चिन्तनं कुर्मः। आरम्भे अत्र उट्टङ्कनदोषः सन्धिः इति एतादृशं लेखनीयं। सन्धिः तत्र अनुस्वारस्य स्थाने नकारः। तर्हि अत्र किं किं लेखनीयम्? आरम्भे उदाहरणार्थं सूत्रं किम्? तत्र सूत्रसंख्या सहित सूत्रं, तथैव अनुवृत्तिसहित सूत्रम् उत्तमम्। अनुवृत्तिसहित सूत्रमिति एकमेव पदम्। सूत्रम् इति अन्तिमे अनुस्वारः न मकारः। तथैव स्तोहोश्चुनाश्चुः संहितायाम् उत्तमम्। तर्हि अत्र एतावत् विभक्तयः, सूत्रेषु विभक्तयः। सूत्रेषु सर्वे ध्यानेन पश्यन्तु। मम चिन्तनमस्ति सर्वैः अत्र लेखनीयमिति। सूत्रेषु विभक्तयः। सूत्रे पदानां विभक्तयः इति अन्यः विषयः। तत्र स्तोः इति षष्ठी, न तु षष्ठी, क्षम्यताम्। श्चुना इति तृतीया। एतस्य लेखनम् अत्र विभक्तिप्रत्ययः क्रमे लेखनीयं वा एतादृशं लेखनीयं वा? न सूत्रे यः क्रमः तम् अनुसृत्य एव लेखितुं शक्नुमः। अनन्तरम् अत्र सूत्रस्य तात्पर्यः, फलितार्थः कः अर्थः इति। इत्युक्ते किम्? अत्र कस्य पदस्य का विभक्तिः, एतेन ज्ञानेन किं भवति? अस्माकं मनसि स्पष्टता भवति। किं भवति? स्तोः स्थाने श्चुना योगेन श्चुः आदेशः। श्चुः आदेशः एव खलु अत्र? अधः सः लिखितवान् वा? सकारस्य शकार च वर्गाभ्यां योगे। तत्र यथा अस्ति तत् चर्चा अस्ति। उत्तमम्। अत्र अहं किं कृतवान्? अनुवृत्तिसहितसूत्रं यदस्ति, एकवारम् अत्र सम्पूर्णतया लिखामि, दर्शयामि। तात्पर्यम् इति नपुंसकलिङ्गपदं वा तात्पर्यः इति पुल्लिङ्गपदं वा? तात्पर्यम् एव अहं सर्वदा कृतवती वा? पश्यामि। द्रक्ष्यामः एकवारम्। उत्तमः प्रश्नः। स्पोकन् संस्कृत मध्ये कुत्रापि तात्पर्यः इति विशेषणमस्ति। यदि संज्ञापदरूपेण प्रायः नपुंसकलिङ्ग एव, यथा भवती उक्तवती, तात्पर्यमित्येव भवेत्। आम्, सत्यं। तर्हि तात्पर्यं, सूत्रस्य तात्पर्यं किम्? अनन्तरम् अत्र चर्चा भवेत्। यत् किमपि अस्ति चेत्, चर्चा इत्युक्ते केचन अंशाः, विशेषांशाः। विशेष अंशाः, अत्र चर्चारूपेण लिखितुं शक्नुमः किं किं भवति इति। नो चर्चा भवतु अविशेषांशः भवतु। तत्र मम चिन्तनं किमस्ति? अत्र सूत्रं तु एतावदेव अस्ति, स्तोहोश्चुनाश्चुः। तदनन्तरम् अनुवृत्तिसूत्रमस्ति एतावत्।
स्तोः चुनाचुः संहितायां। तत्र कस्य पदस्य का विभक्तिः अत्र स्पष्टं जायते, तस्य स्पष्टता भवति। एतेन ज्ञानेन किम्, अत्र सूत्रे अनुवृत्तिसहितसूत्रे एव अन्यानि पदानि स्थापयित्वा एतावत् लेखनं भवितुमर्हति। स्तोः, अत्र अस्ति स्तोः, तस्य अनन्तरं स्थाने इति स्थापितवान्। किमर्थं? स्तोः इत्यस्य षष्टिः इत्युक्ते श्चुना, अनुवृत्तिसूत्रे एव श्चुना अस्ति, तदनन्तरं योगेन इति स्थापितवान्। किमर्थं? तस्य पदस्य तृतीया इति। श्चुः आदेशः संहितायां विषये। अत्र यानि पदानि उपयुक्तानि तत्र यथा व्यवहारे वयं तत्र यत्र आवश्यकम् अस्ति तत्र एव प्रयुक्तानि। स्पष्टं वा? अत्र चर्चारूपेण किमपि नास्ति। अनुवृत्तिसहितसूत्रे यानि पदानि सन्ति तेषां पदानां विभक्तिः का इति चिन्तयित्वा एव अत्र अन्यानि पदानि उपयुक्तानि। तदनन्तरं वयं चर्चारूपेण बहु किमपि लिखितुं शक्नुमः। तन्तवर्णस्य तालवर्णस्य प्रमाणे एतावत् भवति इति। स्पष्टं? महोदय, एक प्रश्न पृच्छामि। कथं चुचुत्वसन्धि नंबर 1? तथा किमपि नास्ति, उदाहरणमात्रेण एव वदन् अस्मि अहम् अत्र। ओके, उदाहरणमात्रेण एव। Because I arranged it according to the सत्यं sequence सत्यम्। एतद् उदाहरणमेव। Okay. एतम् उदाहरणं चिन्तयित्वा भवन्तः अन्येषां सन्धीनाम् अत्र लेखनं कुर्वन्तु। यत्र बहवः सूत्राः सन्ति चेत् तत्रापि लेखितव्यम्। आम्, बहूनि सूत्राणि सन्ति चेत् सूत्राणि इति कुर्वन्तु अत्र। यानि सूत्राणि परन्तु सन्ति तत् उपयोगम् अन्तिमे आगच्छति या अनन्तरम् आगच्छति, एकस्मिन् सन्धिः विषये एव। उदाहरणार्थं द्रक्ष्यामः वा अत्र? अत्र अपवादरूपेण भिन्नं सूत्रमस्ति, तद् लिखतु। प्रायः मुख्यसूत्रं तु सत्त्वसन्धि विषये नश्चव्यप्रशान् इति प्राधान्यसूत्रम् अस्ति। सत्यम्। अत्र अन्तिमे अत्रानुनासिकः पूर्वस्य तु वा इति सूत्रम् अस्ति। अस्तु। अनन्तरम् अनुनासिकात् परो अनुस्वारः इत्यपि। तत्र एव बहूनि सूत्राणि सन्ति। खरवसानयोर्विसर्जनीयः विसर्जनीयस्य सः। तदपि अस्ति अत्र। आमामाम्। तर्हि अत्र प्रामुख्येन एतत् सूत्रमस्ति। तर्हि एतेषामपि गणना अत्र एव भवेत्। सूत्रं मुख्यसूत्रम् एतद्, अन्यानि सूत्राणि इति अत्र एव लिखन्तु। यत्र कुत्रापि बहूनि सूत्राणि सन्ति तत्र यथा भवती उक्तवती तादृशः क्लेशः भवेत्। तत्र मुख्यसूत्रं किं, तदनन्तरं अन्यानि सूत्राणि कानि सन्ति तत्रैव लिखन्तु। महोदय, अत्र अहं ये सूत्राणि कक्षायां पठितवान् त्वमेव अत्र दत्तमस्ति। आमामां, तानि एव लिखन्तु इदानीम्। अनन्तरं यदा अन्यानि सूत्राणि पठिष्यामः तदा पुनरेकवारम् अत्र आगत्य परिशीलनं कर्तुं शक्नुमः। महोदय, अत्र षष्ठी तृतीया इति संख्यारूपेण लिखितुं शक्नोति वा? तत्र किञ्चित् सुलभं भवति। विभक्ति नम्बर् एव करोतु, वर्ड् नास्ति इति। अस्तु, तथा कर्तुं शक्नुमः। अनन्तरं विषये, संहितायां विषये इति किमर्थं तत्र? संहितायां विषये स्तोः स्थाने श्चुना योगेन श्चुः आदेशः संहितायां भवति वा? विषये इति किमर्थं? संहितायां विषये इति न आगच्छेत्।
संहितायाम् इति संहितायाः प्रसङ्गः भवति चेत् इति भवति उक्तमस्ति। भवति एव वा? आम् आम् आम्। तर्हि विषये इति न दातव्यं वा इति भवत्याः अभिप्रायः? इति अहं पृच्छामि। हा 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 आमां सत्यमत्र सप्तमी तु यथा पूर्वकार्यं न सूचयति। अत्र सप्तमी विभक्तिः पूर्वकार्यं न सूचयति। आम् सः एव भेदः अस्माभिः अत्र दर्शनीयः। यत्र यद्यपि उदाहरणार्थम् अत्र कस्यापि पदस्य यदि सप्तमी विभक्तिः अस्ति सूत्रे एव आवर्णे दातुं शक्नोति किल? विषये आवर्णे सप्तमी आवर्णे करोतु, न तु पूर्वकार्यं। तर्हि अत्र विषये इति न लिखामः चेत् संहितायाम् अवसरे इति किमपि लिखितुं शक्नुमः। संहितायां स्थित्यां दशायां स्थित्यां प्रसङ्गे अवसरे दशायां किमपि। अस्तु अस्तु। अनन्तरम् उदाहरणानि स्पष्टं वा? उदाहरणानि अपि यावत् शक्यम् अत्र उदाहरणार्थम् अत्र सकारस्य स्थाने शकारः, अनन्तरं तवर्गस्य स्थाने क्रमेण च वर्गः आगच्छति। यावत् शक्यं तावत् उदाहरणानि लिखन्तु। प्रत्येकस्य प्रसङ्गस्य प्रतिनिधिरूपेण एकमेव उदाहरणं ददतु। प्रत्येकस्य प्रसङ्गस्य सोपानरीत्या सोपानरीत्या इति आवश्यकं नास्ति इदानीं, किन्तु अत्र सकारस्य स्थाने शकारः, तकारस्य स्थाने चकारः, एतत् स्पष्टं भवेत्। अनन्तरम् आगत्य अत्रापि अन्यानि उदाहरणानि स्थापयितुं शक्नुमः, परन्तु आरम्भे तु एकमेव अस्ति चेत् एकमेव प्रसङ्गः, बहवः प्रसङ्गाः सन्ति चेत् तेषाम् उदाहरणानि दृष्ट्वा सुलभतया अवगमनं भवेत् इति चिन्तयित्वा यानि उदाहरणानि भवन्तः आवश्यकानि चिन्तयन्ति तानि लिखन्तु इत्येव विषयः। स्पष्टं वा? दोषः अस्ति सच्चित् स्थाने। आमामां दोषः अस्ति। आम् परिष्करोतु कृपया दोषानपि। सच्चित्। तर्हि अत्र उदाहरणस्थाने शिशुश्चेते सकारस्य स्थाने शकारः आगतः, शिशुश्चेते सच्चित् तकारस्य स्थाने चकारः, जगच्छत्रम् इति। आम् अत्रापि विवरणं दातुं शक्नुमः। तर्हि तेन विस्तारः भवति। इदानीं तु उदाहरणानि एव लिखन्तु, अनन्तरं विस्तारं कर्तुं शक्नुमः। तर्हि एतावत् यदि लेखनं भवति तर्हि सुलभता इति अहं मन्ये। तत्र अनन्तरं भिन्नवर्णैः अपि लिखितुं शक्नुमः सूत्रं, रक्तवर्णैः अनुवृत्तिसहितसूत्रं, हरितवर्णैः यथा भवन्तः चिन्तयन्ति। स्पष्टं वा? तर्हि मम चिन्तनमस्ति सर्वैः अत्र लिखितव्यं। विद्यामहोदया युबि महोदय एव तत्र लिख्येत् इति न। तर्हि मम चिन्तनमस्ति अत्र कति जनाः सन्ति अद्य? 10 वा? अन्यः कः आगतः? कामेश महोदय न, परन्तु तस्य स्थाने सुनीता भगिनी, अतः 10। अस्तु अस्तु। तर्हि क्रमेण गच्छामः वा? मम चिन्तनमस्ति प्रत्येकेन अत्र एकस्य सन्धेः, एकस्य वा कस्यापि एकस्य सन्धेः चिन्तनं कृत्वा तेन तत्र लेखितव्यमिति। उदाहरणार्थम् अत्र के सन्धयः सन्ति? स्वरसन्धिः, आरम्भे सवर्णदीर्घसन्धिः। कः लिखेत्? अहमेव वदामि वा भवन्तः एव वदति? भवान् एव वदतु महोदय। अस्तु तर्हि क्रमेण वदामि। अत्र शैलजा महोदया सवर्णदीर्घसन्धिः, विद्या महोदया गुणसन्धिः, शैलजा पेम्माराजु महोदया वृद्धिसन्धिः,
स्मिता महोदय यण् सन्धिः, युबि महोदय यन्तावान्त सन्धिः, अनन्तरं गुरुराज महोदय पूर्वरूप, पररूप आनन्द महोदय। अन्य कोऽपि अस्ति वा? सुनीता महोदयस्य आम्, तस्यापि अत्र लिखामि। प्रकृतिभावः पररूप उक्तवान् वा? पररूप आनन्द महोदय, प्रकृतिभाव सुनीता महोदय। उत्तमं। स्वरसन्धिविषये ये जनाः सन्ति सर्वैः एकैकस्य सन्धिविषये लिखितव्यं। तथैव व्यञ्जनसन्धिविषये वदामि वा अहमेव? आं महोदय। तर्हि श्चुत्वसन्धिः शैलजा, ष्टुत्वविद्या महोदय, जस्त्वसन्धिः शैलजा पेम्माराजु, चर्त्वसन्धिः स्मिता महोदय। सर्वे शृण्वन्ति वा? आं महोदय। अनुनासिकसन्धिः युबि महोदय, अनुस्वारसन्धिः गुरुराज महोदय, तदनन्तरं परसवर्णसन्धिः आनन्द महोदय। JK महोदय। आम्, उत्तमं। किमर्थं तं विस्मृतवन्तः वयं? परसवर्ण आनन्द महोदय, अनन्तरं गुमुडागमसन्धिः सुनीता महोदय, तथैव पूर्वसवर्ण छत्व सत्व च JK महोदय। बोनस्। पूर्वसवर्णः छत्व सत्व एकमेव अवशिष्टः। पूर्वसवर्ण छत्व सन्धिः इति JK महोदय इति चिन्तयामः। सत्वसन्धिः यवलोपसन्धिः, सन्धिद्वयं कः करोति? आं करोमि महोदय। तर्हि सत्वसन्धिः शैलजा, यवलोपसन्धिः कः करोति? अन्यः कोऽपि वदतु। गोयिङ्ग् 1 गोयिङ्ग् 2 यवलोपसन्धिः। अहं करोमि। अस्तु, उत्तमम्। महोदय मम कृते ष्टुत्व वा ष्टुत्व इति लिखितवान् अहं। ष्टुत्व। पुनरेकवारं वदामि, सर्वे कृपया लिखन्तु। कोऽपि अत्र वाट्साप् मध्ये अपि स्थापयतु। अहं लिखामि, वदामि, कृपया कोऽपि तत्र कक्षायाः अनन्तरं वाट्साप् मध्ये अपि स्थापयतु। शैलजा सवर्णसन्धिः, सवर्णदीर्घसन्धिः सत्व श्चुत्व, विद्यामहोदया गुणसन्धिः ष्टुत्व यवलोप, शैलजा पेम्माराजु महोदया वृद्धिसन्धि जस्त्वसन्धिः, स्मिता महोदया यण् सन्धिः चर्त्वसन्धिः, युबि महोदय अन्तावान्तादेश अनुनासिकसन्धिः, गुरुराज महोदय पूर्वरूपसन्धिः अनुस्वारसन्धिः, आनन्द महोदय पररूपसन्धिः परसवर्णसन्धिः, सुनीता महोदय प्रकृतिभावसन्धिः गुमुडागमसन्धिः, JK महोदय छत्वसन्धिः, तथैव पूर्वसवर्णसन्धिः। स्पष्टं वा? सर्वेषां सन्धीनां परिगणना अभवत् इति मन्ये। तर्हि अत्र यथा अहं लिखितवान् तम् अनुसृत्य यदि भवन्तः अन्यत् किमपि चिन्तयन्ति चेत् विसर्गसन्धिविषये अनन्तरं द्रक्ष्यामः। तत्र कानि सूत्राणि सन्ति वयं न पठितवन्तः खलु एतावत्पर्यन्तम्। स्पष्टं वा? तर्हि एतावत् लेखनीयम् इति मम चिन्तनं। भवद्भिः अन्यत् किमपि चिन्तनमस्ति चेदपि तथा लिखितुं शक्नुवन्ति। भवताम् अन्यत् चिन्तनमस्ति चेदपि चिन्ता मास्तु, लिखतु कृपया, लिखन्तु। कालनिर्णयः किमपि अस्ति वा? आगामि शनिवासरात् पूर्वं गूगल डॉक मध्ये एव गृहपाठः गूगल डॉक मध्ये एव अत्रैव स्थापयन्तु। अत्रैव स्थापयन्तु कृपया, नो चेत् अन्यत् नूतनस्य डॉक किमपि स्थापयामः वा?
न तत्र एकस्मिन् स्थले कुर्मः चेत् सम्यक् रीत्या भवति। सत्यं सत्यं। तर्हि एकस्मिन् पत्रिकायाम् तत्र एव, परन्तु कस्यां पत्रिकायाम्? एकस्यामेव पत्रिकायां। नूतनपत्रिका अहम् इदानीं रचयामि महोदय। अस्तु तत्र अस्तु। एव सर्वा No, I हा have given edit permission for this, so you can all edit it here itself. अत्र एव। अत्र रेफरेन्स् रूपेण भवतु। एक डॉक्युमेंट रेफरेन्स् रूपेण भवतु, अन्यः ड्राफ्ट् रूपेण भवतु। अस्तु, तथापि कर्तुं शक्नुमः। महोदय फार्मेट् दत्तवान् किल? हा, स्थापयामि वा अत्र? Mahodaya, why don't you put it below our sandhi itself, so it will be in one place. So Bhavan तत्र एव वयमपि कर्तुं शक्नुमः महोदय, एकस्मिन् स्थले एव कर्तुं शक्नुमः। Just one document, Mahodaya. Just too many documents we will forget. सत्यं सत्यम्, अत्र एव स्थापयतु। अत्र सर्वे अत्र एव कॉपी पेस्ट कर्तुं शक्नुमः, तत्र एव सुलभं भवति। Copy of the document. किम् अस्ति? You can make your own copy of the document. आम् करोमि, तत् करोमि, एक कॉपी करोमि। भवन्तः सर्वे अत्र एव स्थापितुं शक्नुमः। तर्हि अत्र कलर कोडिंग यथा कथं कुर्मः इति भवन्तः चिन्तयन्तु। तर्हि एतावत् लेखनं भवेत् इति मम चिन्तनं। स्पष्टं? तर्हि ये लिखन्ति अग्रिमे शनिवासरे कृपया निरूपणमपि कुर्वन्तु, किं लिखितमस्ति, कानि उदाहरणानि सन्ति। अनन्तरम् अपवादम् इति अस्ति किल, अतः तत्र अपि एकं स्थानं भवति चेत् यत्र अपवादसूत्रमस्ति तदपि स्थापयतु तत्रैव अग्रे गत्वा। एतद् मुख्यसूत्रम्, अपवादसूत्रं, बहूनि सूत्राणि सन्ति चेत् किम्, अपवादसूत्रमस्ति चेत् किम् इत्यस्य चिन्तनं कृत्वा अत्र एव स्थापयन्तु। कथम् इति भवन्तः एव चिन्तयन्तु। एकवारं वदतु, अनुनासिका अस्ति वा अनुस्वारसन्धिः अस्ति वा? भवतः कृते वा? अनुस्वार इति लिखितवान् अहम्। अनुस्वार, पूर्वरूप अनुस्वार। सत्यं। धन्यवादः। तर्हि अग्रिमायां कक्षायां भवन्तः सर्वे लिखित्वा यत् लिखितं भवद्भिः तस्य निरूपणमपि कुर्वन्तु कृपया। सर्वान् पाठयन्तु। यानि सूत्राणि येषां सन्धीनां लेखनं भवद्भिः कृतं तेषां विषये अन्यान् सर्वान् पाठयन्तु च अग्रिमायां कक्षायाम्। उत्तमं वा? So Mahodaya, we create a new document, each one creating one shlok or one sutra? अत्रैव एकस्यां पत्रिकायाम् एव सर्वे लेखितुं शक्नुवन्ति। अनन्तरं योजयामः महोदय। पूर्वं प्रथमतया वयं स्वयमेव लिखामः एक डॉक्युमेंट, अनन्तरं दोषपरिहारं सर्वं कृत्वा पीर् रिव्यू कृत्वा अनन्तरं योजयामः। अस्तु, तर्हि किं कुर्मः? तर्हि प्रत्येकेन भिन्ना पत्रिका रचनीया वा? आम्, एतत्तु रेफरेन्स् रूपेण भवतु। वयं सर्वे स्वयमेव लिखामः, अनन्तरं सङ्कलनं कुर्मः। अस्तु, तर्हि तथैव कुर्मः। समयस्य अभावात् तदेव निर्णयः इति चिन्तयामः। सर्वे कृपया स्वस्य एव पत्रिकां स्थापयन्तु। तत्र भवतः स्वस्य केषां सूत्राणां सन्धीनां लेखनं भवति तत्र लिखन्तु। अग्रिमायां कक्षायां स्वस्य लिखितां पत्रिकायाम् अत्र निरूपणं कुर्वन्तु। अनन्तरं सङ्कलनं कुर्मः। भवत्सु कोऽपि एकः जनः एव सर्वासां पत्रिकानाम् एकस्मिन् स्थले एव सङ्कलनं कर्तुं शक्नोति। अनन्तरं तावदेव। Mahodaya, it will be too confusing. Let us all, I'll take a copy. We will all do it here itself, so it will be easy to cut, copy, paste, and and whoever teaching take turns for teaching on some weeks, and then after teaching we can edit that time, and then let it be in one place.
one document, but there will be no conflict, like who is No. writing or what somebody's. No. No. Mahodaya, it's Google better Docs that can it is handle all that. separate, Google Mahodaya. Docs can I handle prefer that. it Yeah, that yeah. way. Handle that. Mahodaya, That works a lot. Mahodaya, Yeah. I think if we choose the color, then I think it should not be any problem. We will write with our own paragraph in our own section no, why don't we? rather than having multiple docs. You have to give me one Mahodaya, I decision. think the best I think in my opinion is just leave this document, take the format that has been provided today, each one create the assignment that he has, and he can talk about it if he wants, but then afterward we can Combine it collect one. everything in one Okay. Yes, document. I agree Okay. with you, Mahodaya. That's what I am also saying. Okay, all right. It's not important whose suggestion it is. We have to just agree on one suggestion. That's more important. So let's go ahead with that in the interest of time. Everybody, please create your own draft, present it in the next class. Then we will have someone bring it all together after corrections and all. Yes. Fair enough? Yes. I think All that right. will be the Let's best. move on. Let's move on. Okay. Avoid the discussions. Very good. All right. Good. तर्हि अग्रे सरेम. Yes. विसर्गसन्धिविषये प्रश्नाः सन्ति वा? आं महोदय, अत्र वदतु. एषः सः इति पदद्वये विसर्गस्य यकारादेशः भवति विकल्पेन इति किमपि अस्ति? अस्ति. यदा वयं सूत्राणि पठेम तत्र स्पष्टता भवति. अस्तु. अत्र अभ्यासरूपेण अष्टपञ्चदश पुटे केवलम् एषः सः इति पदद्वयेः एव विकल्पः यकारः भवति वा? नो चेत् क्षम्यताम् एकनिमेषं. 15 अत्र विकल्पद्वयं दत्तं किल, तत्र अभ्यास सन्धिः कुरुत इति दत्तं. सन्धिं कुरुत एषः रजोगुणसमुद्भवः तत्र वा? न, 85 अपहृतज्ञानाः आसुरम्. उपरितन उदाहरणे अपहृतज्ञानाः आसुरम्. तत्र विकल्पद्वयं दत्तवन्तः. सत्यं. तत्रापि विकल्पेन भवति वा? तत्र यकारस्य लोपः विकल्पेन. यकारस्य लोपः विकल्पेन वा? आम्. यदि अनन्तरं स्वरः अस्ति चेत्, अनन्तरं हल् वर्णः अस्ति चेत्, हश् वर्णः अस्ति चेत् तु नित्यम्. आम्. सर्वे पश्यन्ति वा तत्र? पुनरेकवारं वदामि अहम्. अपहृतज्ञानाः आसुरम् इति उदाहरणमस्ति. अपहृतज्ञानाः आसुरम् इति उदाहरणम्. सर्वे पश्यन्ति वा अत्र? दृश्यते वा? तर्हि अत्र कीदृशः सन्धिः अत्र? विसर्गसन्धिः. तत्तु स्पष्टम्. तत्रापि तत्र पर्यायाः सन्ति, सोपानानि सन्ति. कस्मिन् सोपाने एतस्य गणना भवति? अत्र यदि पश्यन्ति चेत् अत्र अनन्तरं खर् वर्णः नास्ति, तस्मात् कारणात् एषः पर्यायः नास्ति. अनन्तरं विसर्गात् पूर्वम् इच् नास्ति, विसर्गात् पूर्वम् आकारः अस्ति. तर्हि एतदपि नास्ति. तर्हि तृतीये पर्याये किं भवति? विसर्गात् पूर्वम् आकारः, विसर्गात् अनन्तरम् अच् वा हश् वा. तर्हि अत्र किं भवति? विसर्गस्य लोपः इति सामान्यतया मया उक्तमस्ति. विसर्गस्य लोपः तत्र यदि अच् अस्ति चेत् विकल्पेन भवति, हश् अस्ति चेत् नित्यं भवति. विसर्गस्य लोपः अच् अस्ति चेत् विकल्पेन, हश् अस्ति चेत् नित्यं. यत्र विसर्गस्य लोपः
विकल्पेन भवति तत्र पक्षद्वयम् एकस्मिन् पक्षे लोपः अन्यस्मिन् पक्षे किं भवति विसर्गस्य स्थाने यकारः एव तिष्ठति य यकार आगच्छति तर्हि अत्र किं भवति अपहरत 3A 3B ज्ञानाय इति चिन्तयतु आरम्भे लोपः यद्यपि वयं विसर्गस्य इति वदामः विसर्ग साक्षात् लोपः विसर्गस्य न भवति यकारस्य भवति अत्र यद्यपि मया किमुक्तमस्ति विसर्गस्य लोपः यदा वयं सूत्राणि पठिष्यामः तदा स्पष्टता भवेत् साक्षात् अत्र लोपः विसर्गस्य न यकारस्य भवति तर्हि यकारस्य लोपः अत्र विकल्पेन तर्हि पक्षद्वयम् अत्र प्रथमे पक्षे किं भवति लोपः इति चिन्तयामः लोपः भूत्वा अपरतज्ञान आसुरम् इति एकः द्वितीयः पक्षः आसुरम् इति उत्तमम् ज्ञानाय यकार अस्ति वर्णमेलनं कृत्वा किं भवति अपहरत् अहरत् नास्ति क्षम्यताम् अप अस्ति मध्ये अप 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 इति द्वितीये पक्षे किम् अभवत् यकारः यथा पूर्वं तथैव तिष्ठति वर्णमेलनं भूत्वा अपहरतज्ञानायासुरम् इत्यपि रूपं भवितुम् अर्हति सामान्यतया एतादृशं रूपं न दृश्यते गीतायां वा अन्यत्र कुत्रापि सामान्यतया एतादृशं रूपं न दृश्यते सामान्यतया यकारस्य लोपं कृत्वा यद् रूपं सिद्ध्यति तस्य एव प्रयोगः दृश्यते स्पष्टम् यदि अत्र आरम्भिकवर्णः हश् वर्णः अस्ति चेत् यकारस्य लोपः नित्यम् तत्र तु विकल्पः नास्ति स्पष्टं वा विद्या महोदय आम् तर्हि सूत्राणि पठेम तत्र बहवः क्लेशाः न सन्ति किन्तु तस्मात् पूर्वम् एकवारं श्लोकान् गृहीत्वा सन्देः अभ्यासः भवेत् इति मम चिन्तनम् अन्यः प्रश्नः महोदय अनन्तरं रेखा सन्धि अनन्तरं फलितरूपं यत् अस्ति तत् एकस्मिन् रेखायामेव लेखनीयं वा तथापि नियमः नास्ति बहु उत्तमः प्रश्नः सन्धेः अनन्तरम् उपरि एका एव रेखा स्थापनीया वा न सन्धिकार्यं कृत्वा यत् रूपं सिद्ध्यति तस्मिन् रूपे पदद्वयोः उपरि एका एव रेखा स्थापनीया वा इति प्रश्नः बहु उत्तमः प्रश्नः तत्र लेखनशैलीम् अनुसृत्य वयम् अस्माभिः विवक्षा यथा अस्ति तथा लेखितुं शक्नुमः कुत्रचित् एका एव रेखा दृश्यते कुत्रचित् मध्ये विरामः दृश्यते तत्र नियमः इति किमपि नास्ति व्याकरणदृष्ट्या यदि भवती एतादृशं लिखति चेदपि तत्र दोषः तत्र स्पष्टता न भवति खलु तस्मात् कारणात् एतादृशं लेखनं समीचीनम् स्पष्टं वा अन्यः प्रश्नः सर्वैः कृतं वा गृहकार्यं पूर्वम् आं महोदय महोदय तत्र सवर्णदीर्घसन्धि आगतुं शक्नोति किल तस्मात् कारणात् एव मिलित्वा लेखनं न भवितुमर्हति अत्र सवर्णदीर्घः आगन्तुं शक्नोति वा इति प्रश्नः प्रश्नद्वयम् अत्र भवत्याः प्रश्नः अस्ति अत्र लोपकार्यं कृत्वा अनन्तरं सवर्णदीर्घसन्धिः भवितुम् अर्हति वा न इति तत्र लोपः शाकल्यस्य इति सूत्रम् अहम् उक्तवान् तत् सूत्रं कुत्र आगच्छति अष्टाध्याय्यां सर्वैः प्रश्नः अवगतः वा महोदयायाः प्रश्नः अस्ति अत्र यदि अपहरतज्ञान आसुरम् इति सोपानम् एव अस्ति अन्तिमं रूपं नास्ति चेत् अस्मिन् अवसरे
प्रथमपदस्य अन्ते आकारः, द्वितीयपदस्य आरम्भे आकारः, आकार आकारयोः योजनेन सवर्णदीर्घसन्धिं कृत्वा आकारादेशः पूर्वपरयोः स्थाने एकमेव आकारादेशे भूत्वा अपहृतज्ञानासुरम् इति भवितुम् अर्हति वा इति प्रश्नः। लोपः शाकल्यम् इति यवलोपसन्धि मध्ये आगच्छति। सुरम् इति रूपं भवितुम् अर्हति वा इति प्रश्नः अस्ति। वदतु महोदय। लोपः शाकल्यस्य इति यवलोपसन्धि मध्ये आगच्छति। यवलोपसन्धि तु नाम सन्धे एव, व्यवहारे एक अभिधानमस्ति, तस्य किमपि व्याकरणे महत्त्वं नास्ति। व्याकरणशास्त्रे तु सूत्रं किमस्ति? लोपः शाकल्यस्य। लोपः शाकल्यस्य किम् अभवत् अत्र? न्यू इंटरफेस दृश्यते अत्र। धातुपाठः अस्ति, क्षम्यतां, सूत्रपाठः नास्ति। सूत्रपाठे अत्रापि नूतना योजना दृश्यते। नीलेश महोदयेन कार्यं कृतं किमपि। तर्हि लोपः शाकल्यस्य, लोप शाकल्यस्य किमर्थं न दृश्यते अत्र? यदि सूत्रसङ्ख्या 8 न, सूत्रसङ्ख्या अत्र अस्ति। किमस्ति? 8 वदतु। 8 तृतीय 9 नवति 99 वा? न 90 एव। 90 न 19 89 क्षम्यताम्। न 19 19 महोदय। 19 लोपः शाकल्यस्य इति सूत्रमस्ति। सूत्रसङ्ख्या का? 8 त्रिपाद्याम् अस्ति एषः श्लोकः लोपः शाकल्यस्य। सवर्णदीर्घसूत्री सवर्णदीर्घ विधायकसूत्रं किमस्ति? सवर्णदीर्घ विधायकसूत्रम् अकः सवर्णदीर्घः। शैलजा महोदय स्मरति वा? अकः सवर्णे दीर्घः। अकः सवर्णे दीर्घः। तस्य संख्या षष्ठाध्याये। तर्हि कस्मिन् अध्याये? षष्ठाध्याये। एतत् तु स्पष्टम्। लोपः शाकल्यस्य इति सूत्रं त्रिपाद्याम्। तर्हि किं भवति? एतं सूत्रं प्रति एतत् कार्यं भवति इत्येव नास्ति। एतं सूत्रं प्रति अकः सवर्णे दीर्घः सूत्रम् अत्र आगत्य पश्यति इति चिन्तयतु। अस्मिन् अवसरे अकः सवर्णे दीर्घः इति सूत्रम् आगत्य पश्यति चेत् तेन सूत्रेण किं दृश्यते? तस्य सूत्रस्य दृष्ट्या इति चिन्तयतु। अस्मिन् प्रसङ्गे अकः सवर्णे दीर्घः सूत्रम् आगत्य पश्यति। तस्य सूत्रस्य दृष्ट्या एतत् सोपानं न भवति एव, नास्ति एव। तस्य सूत्रस्य दृष्ट्या एतदेव दृश्यते इति आशयः। पुनरेकवारं वदामि। अत्र लोपः शाकल्यस्य, लोपः शाकल्यस्य इति सूत्रम् आगत्य कार्यं करोति। तस्य सूत्रस्य का संख्या? 19 इति वा?
तेन सूत्रेण किं कार्यं भवति? एतत् कार्यं भवति, एतत् सोपानम्। अस्मिन् प्रसंगे अकस्सवर्णे दीर्घः, अकस्सवर्णे दीर्घः, तस्य का संख्या? 6.1.99 61 101। एतत् सूत्रम् आगत्य पश्यति चेत् एतस्य सूत्रस्य दृष्ट्या किं दृश्यते इति प्रश्नः। एतस्य सूत्रस्य दृष्ट्या एतत् कार्यं न भवति, एतत् कार्यं सिद्धं नास्ति, क्षम्यताम्, एतत् कार्यं सिद्धं नास्ति। एतस्य सूत्रस्य दृष्ट्या एतदेव रूपं दृश्यते। अस्मिन् प्रसंगे अकस्सवर्णे दीर्घः भवितुं नार्हति। एतत् सूत्रम् विसर्गसन्धि सूत्रं कुत्र अस्ति महोदय? प्रथमं ज्ञानाः अनन्तरमेव ज्ञानाय आगच्छति किल? प्रथमसोपाने तत्र ज्ञानाः एव। न न न, अत्र विसर्गसन्धिविधायकसूत्राणि कार्यं कुर्वन्ति, तस्य विषये वयं न पठितवन्तः, तस्य चर्चा इदानीम् आवश्यकी नास्ति। अत्र अस्माकं विषयः कः? एतस्मिन् सोपाने लोपः शाकल्यस्य आगत्य कार्यं करोति। किं कार्यं करोति? यकारस्य लोपः इति कार्यं कृत्वा एतद् रूपं सिद्ध्यते। अनन्तरं किं भवति? सर्वाणि सूत्राणि आगत्य पश्यन्ति, मम कार्यम् अत्र भवितुम् अर्हति वा न इति। एतदपि सूत्रम् आगत्य पश्यति, मम कार्यम् अत्र भवति वा न इति। तत्र किं भवति? यस्मात् एतत् सूत्रं त्रिपाद्यां, तस्मात् कारणात् एतेन सूत्रेण किं कार्यं कृतमस्ति तत् कार्यम् एतस्य सूत्रस्य दृष्ट्या साक्षात् वर्तते एव नास्ति एव। एतस्य सूत्रस्य दृष्ट्या एतदेव रूपं दृश्यते। तर्हि अस्मिन् प्रसंगे एतत् सूत्रं चिन्तयति, मम तु कार्यं नास्ति एव अत्र। किमर्थम्? अत्र अकस्सवर्णे दीर्घः इत्यस्य प्रसक्तिः एव नास्ति। स्पष्टं वा? पूर्वत्र सिद्धं। Second line it is not there, but third line you can do, right? Which one? After the third line, apahruta jnana ashuram. After that you can apply the savarna dirgha sandhi. No. So how did this form come? This come from lopa sakalyasya. Correct. Now the work done by lopa shakalyasya, that doesn't exist for this sutram. Because the number is ahead of Savarna. Okay. Not just ahead, it's in Tripadi. Yeah, correct. Ahead is not the issue here. It is because in Tripadi the first shloka is Purvatra Siddham. So whatever work is done by this sutram, which is in Tripadi, its work is not visible for the previous sutras. When this sutra comes and says, okay, what should I do now? It is not looking at this form. For this sutra, only this form is visible. Okay, good. And when this form is seen, it says, I have no job to do here because it is not a Savarna Dirgha Sandhi. Yeah, this is not. परन्तु यदि विसर्गसन्धिः अपि त्रिपाद्याम् अस्ति तर्हि महोदय, विसर्गसन्धिविषये सूत्राणि अस्माभिः न पठितानि एतावत् पर्यन्तम्। तर्हि विसर्गसन्धिविषयसूत्राणां विषये चर्चा इदानीं मास्तु। चर्चा इति न महोदय, इदानीं फोर्थ लाइन दृष्ट्या थर्ड लाइन नास्ति, सेकेंड लाइन इति भवता उक्तम्। अहं चिन्तितवती यदि विसर्गसन्धिसूत्रम् अपि त्रिपाद्याम् अस्ति तर्हि सेकेंड लाइन इव नास्ति, प्रथममेव भवति। न विसर्गसन्धिविषये सूत्राणि कुत्र सन्ति इति अहम् उक्तवान् वा? न। तर्हि तस्य चिन्ता मास्तु इदानीम्। अस्तु। विसर्गसन्धि विषय सूत्राणि यदा पठिष्यामः तथा तस्य चर्चा समीचीना भवितुम् अर्हति। अस्मिन् अवसरे अत्रैव पश्यन्तु, अत्र एतस्य कार्यं भवति वा न इत्येव। अत्र पूर्वं कानिचन सूत्राणि आगत्य कार्यम् अभवत्, तदनन्तरं लोपः शाकल्यस्य इत्यस्य प्रसक्तिः, तदनन्तरम् एषः प्रश्नः। स्पष्टम्? शैलजा महोदय? आं महोदय। अस्तु महोदय। उत्तम प्रश्न। एतस्य उदाहरणं एतदेव बहु उत्तम उदाहरणं, कार्यसिद्धम् इति। तत्र पूर्वत्रासिद्धम् इत्यस्य
किम् असिद्धम् इत्यस्य विषये अपि व्याकरणशास्त्रे चर्चा भवति। शास्त्र असिद्धं कार्य असिद्धम् इति द्वे प्रकाराः भवन्ति तत्र। अत्र किं भवति, एतेन सूत्रेण यत् कार्यं कृतं तत् कार्यं न दृश्यते। एतेन सूत्रेण यत् कार्यं कृतं तत् कार्यं पूर्वं विद्यमानेन सूत्रेण न दृश्यते। पूर्वस्य अत्र तस्य दृष्ट्या कार्यं न दृश्यते इत्येव विषयः। अस्तु, अन्यः प्रश्नः? गृहपाठं सर्वैः कृतम् इति सर्वे वदन्ति। कृतम् इति मन्ये सर्वैः। तर्हि अग्रे सरेम। अन्यः प्रश्नः नास्ति चेत् कस्यचित् अध्यायं कश्चन अध्यायः कञ्चन अध्यायं द्रक्ष्यामः इति मम चिन्तनमस्ति। उदाहरणार्थं भगवद्गीता। फिफ्टीन् द्रक्ष्यामः वा? आम् महोदय। प्रायः तस्य पारायणं भवति बहुवारं सर्वत्र। तर्हि संस्कृतभाषायां कुत्रापि लिखितम् अस्ति वा? हा, अत्र एतद् दृष्ट्वा अग्रे पठितुं शक्नुमः। हा, दृश्यते वा? हा, तर्हि अत्र शैलजा महोदय अत्र एतस्मिन् श्लोके के सन्धयः सन्ति इति वदतु एकवारं शीघ्रमेव। अहं वा? आमां, भवती एव। श्रीभगवान् उवाच तत्र सन्धि नास्ति। ऊर्ध्वमूलं मदशाखं तत्रापि किमपि सन्धिः नास्ति। अश्वत्थं तत्र अनुस्वारसन्धिः अस्ति। प्राहुरव्ययं, प्राहुः अव्ययं तत्र विसर्गसन्धिः। रेफादेशः। छन्दांसि यस्य पर्णानि यस्थं तत्र अनुस्वारसन्धिः। वेद सः इति अत्रापि विसर्गलोपः। वेदवित्। उत्तमं। तर्हि अत्र यस्तम् इत्यत्र यः तं। यः तं, तत्र विसर्गसन्धिः तथैव अनुस्वारसन्धिः अपि। उत्तमं। तर्हि ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुः अव्ययम्। प्राहुः अव्ययम्, अत्र रेफः किमर्थम्? विसर्गस्य अनन्तरम् अच् अस्ति। विसर्गात् पूर्वं अकार आकार विना अन्य अच् अस्ति। तर्हि कः पर्यायः यत्र यथा अस्माभिः पठितमस्ति? एतेषु द्वितीयपर्यायः। द्वितीय इच् अस्ति। इच्, तर्हि उकारस्य गणना इच् मध्ये। प्राहुः उकारः अस्ति विसर्गात् पूर्वम्, इच् प्रत्याहारे अन्तर्भूतः, तर्हि रेफः। अनन्तरं छन्दांसि यस्य पर्णानि यः तम्, अत्र विसर्गस्य स्थाने सकारः किमर्थम्? प्रथम खर् वर्णः अस्ति, अतः प्रथमस्तरः। कः सः वर्णः खर् प्रत्याहारे? यः तं, तर्हि तकारः खर् प्रत्याहारे। खर् प्रत्याहारे अस्ति चेत् प्रथमसोपाने एव कार्यं भवति। तर्हि विसर्गस्य स्थाने सकारः, तकारः अस्ति चेत् सकारः तु पूर्वं यथा अस्ति तथैव तिष्ठति। उत्तमम्। उत्तमं। तर्हि अनन्तरं यस्तं वेद। वेदः इति अस्ति वा? न, वेद एव। वेद एव। तर्हि सः अत्र विसर्गस्य लोपः। उत्तमं, बहु उत्तमं। प्रश्नः अस्ति वा अन्येषां कोऽपि अत्र? तर्हि वेद इति नामपदं नास्ति।
तस्य चर्चा अनन्तरं कुर्मः। सन्धिः कुत्र अस्ति इत्यत्र एव अस्माकं लक्ष्यम् इदानीम्। एतस्य सन्धिविषये कोऽपि प्रश्नः अन्येषां नास्ति वा? तर्हि अग्रिमश्लोक एषः। विद्यामहोदय। अधः च ऊर्ध्वम्। अधः च ऊर्ध्वम् अधश्चोर्ध्वम्। ओकारः अधः च ऊर्ध्वम्। तत्र कः सन्धिः इत्यपि वक्तुम् इच्छति वा भवती? वदतु तर्हि। आम्, अधः च तत्र किम् अभवत्? अधः विसर्गस्य लोपः भवति। कथं लोपः वा अत्र? भवती एतादृशं उक्तवती खलु? अधः च ऊर्ध्वम्। ऊर्ध्वम् इति ह्रस्व वा दीर्घ? ह्रस्व ऊर्ध्वम्। ह्रस्व अस्ति वा? ऊर्ध्व प्रायः दीर्घ भवति। दीर्घः एव। ऊर्ध्वम्। तर्हि अत्र आरम्भे किं भवति? अधः च ऊर्ध्वम्। अत्र श्लोके तु पदं किमस्ति? अधश्चोर्ध्वम्। शकारः भवति। अस्तु। शकारः स्तोश्चुनाश्चुः वा? तर्हि आरम्भे किं भवति? न, विसर्गस्य सकारः भवति प्रथमं। विसर्गस्य स्थाने सकारः भवति। अधश्च। तर्हि तत्र अनन्तरं सकारः शकारः भवति। स्तोश्चुनाश्चुः। उत्तमम्। अधश्च अनन्तरम् अत्र किं भवति? चो प्लस रूपं किम् अस्ति अत्र? फलितरूपे कः वर्णः दृश्यते? अत्र उकारः। न किं कुर्मः अस्माभिः प्रक्रिया? अकारः उकारः महोदय। किं करोतु? आरम्भे फलितरूपे कः वर्णः इति पश्यतु। आरम्भे फलितरूपे अत्र कः वर्णः अस्ति? अत्र कः वर्णः? चो अस्ति महोदय। तर्हि कः वर्णः? नूतनः कः वर्णः दृश्यते अत्र? ऊर्ध्वं तु यथा पूर्वम् अस्ति, चकार अपि यथा पूर्वं दृश्यते। तर्हि कयोश्चित् स्थाने अत्र नूतनः वर्णः आगतः खलु? नूतनः वर्णः कः अत्र? ओकारः। अत्र ओकारः दृश्यते। ओकारः इति किम्? ओकारस्य का संज्ञा कृता महर्षि पाणिनिना? तत्र गुणसन्धिः कृतम्। अकारः उकारः मेलनेन ओकारः भवति। तस्य चिन्तनम् अनन्तरं करोतु। आरम्भे ओ इत्यस्ति चेत् गुण इति स्पष्टता भवति मनसि। इति स्पष्टता भवति च अनन्तरं अत्र गुणसन्धिः भवति। गुणसन्धिः कदा भवति? तस्य चिन्तनं सुलभतया भवितुमर्हति। अस्तु। सः एव मम आशयः। फलितरूपे नूतनवर्णः कः इति आरम्भे द्रष्टव्यम्। तं दृष्ट्वा कीदृशः सन्धिः इत्यस्य ऊहा कर्तुं शक्नुमः। गुणसन्धिः भवति। अनन्तरम् अत्र द्रक्ष्यामः। आम् सत्यम्, अत्र आरम्भे अकारः अनन्तरम् उकारः। तस्मिन् प्रसङ्गे तु गुणादेशः एव तादृशम्। अग्रे प्रसुताः तस्य शाखाः। कः सन्धिः अत्र? तत्रापि विसर्गसन्धि। विसर्गस्य स्थाने सकारः आदेशः। किमर्थं? किं सोपानं? प्रथमं द्वितीयं? प्रथमं सोपानं कर्
कर् प्रत्याहार हाँ, तकार खर् प्रत्याहारे अस्ति कर् तस्मात् कारणात्। प्रत्याहारे उत्तमम्। अग्रे शाखाः शाखाः। हाँ, तर्हि किम् अभवत् अत्र? तत्र अपि विसर्गस्य अदृशं भवति लोपः, लोपः अदर्शनं लोपः। किमर्थम्? प्रायः विरामः अस्ति न न न, तत्र विरामः नास्ति। अत्र गकारः अनन्तरं गकारः अस्ति। हाँ, विसर्गात् तृतीय पूर्वं सोपान राइट? विसर्गात् पूर्वं कः वर्णः महोदय? आकारः। आकारः हाँ, तर्हि एतस्मिन् सोपाने परपदस्य आरम्भे हश् अस्ति चेत् लोपः नित्यम् इति अस्माभिः आम् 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 अद्यैव लोपः दृष्टमस्ति। नित्यम् आम् हाँ, तर्हि अस्तु शाखाः विसर्गस्य लोपः भवति लोपः नित्यम् नित्यम्। अग्रे अनन्तरं गुणप्रवृद्धाः हाँ, तत्रापि तावदेव। अग्रे गुणप्रवृद्धाः विषयप्रवालाः तत्र किमपि नास्ति। नास्ति। हाँ, अधः तत्र अपि समानमेव अधः च यथा पूर्वं। यथा पूर्वम् अतः अधः च मूलानि मूलानि अनुसन्ततानि। कः सन्धिः? कार्यं किम् अभवत्? अत्रापि चिन्तयतु। फलित न न न तथा न, फलितरूपे नूतनः वर्णः कः? मूलानि अनुसन्ततानि। यकारः नूतनः वर्णः। हाँ, यकारः नूतनः अस्ति चेत् कः सन्धिः? यण् सन्धिः। न न, यण् सन्धिः। हाँ, इकारस्य स्थाने यकारादेशः भवति। आम् आम् आम्। तर्हि अग्रे अनुसन्ततानि कर्माणुबन्धीनि मनुष्यलोके किमपि नास्ति। नास्ति। उत्तमम् उत्तमम्। अग्रे धन्यवादः। बहु उत्तमम्। शैलजा महोदय, पेमाराजु महोदय, तृतीयस्य एव करोतु। यद्यपि अत्र श्लोकद्वयं दृश्यते, अत्र दृश्यते वा? आम्। न रूपमस्येह तथोपलभ्यते। न रूपम् अस्य इह। तर्हि कुत्र सन्धिः अत्र? न रूपम् अस्य इह, अस्य प्लस् इह। रूपम् अस्य अत्र सन्धिः भवति वा? न महोदय, पदम्। लिखामि एकवारं। शनैः शनैः एव गच्छामः। रूपम् अस्य इह इति भवती उक्तवती, समीचीनं तत् सर्वं। तर्हि अत्र सन्धिः भवति वा? अत्र रूपमस्य आम् अस्ति। कथं वा अत्र सन्धिः वक्तुं शक्नुमः? अत्र वर्णमेलनमेव खलु? वर्णमेलनमेव। परिवर्तनं नास्ति, वर्णमेलनमेव, तर्हि सन्धिः नास्ति। तर्हि अग्रिमे किं भवति? अत्र फलितरूपं किमस्ति? रूपमस्येह इति रूपं। अत्रापि यथा पूर्वमहम् उक्तवान्, अत्र पूर्वे यानि रूपाणि सन्ति तत्र के वर्णाः सन्ति, फलितरूपे के वर्णाः सन्ति इति एकवारं स्थूलतया पश्यन्तु। अत्र हकार अस्ति, यकार अपि अस्ति, मध्ये नूतनः वर्णः किमपि अस्ति। अत्र कः वर्णः? सः नूतनः एकारः। सः कस्य स्थाने आगतः? अकार इकारयोः स्थाने। तर्हि कः सन्धिः? वृद्धि। एकारस्य कुत्र गणः भवति? एकार ओकारयोः एङ् इति गुणसन्धिः। अदेङ् गुणः। तर्हि गुणसन्धिः। तर्हि अग्रे तथोपलभ्यते। तथा उपलभ्यते। उत्तमं। कः सन्धिः? विसर्ग
नूतन कः वर्णः? ओकारः आगति ओकारः। तर्हि ओकारः इत्युक्ते किं? का संज्ञा तस्य? गुणसन्धि एव। गुणसन्धि एव। आकार उकारयोः मेलनेन ओकारः, गुणसन्धिः। अग्रे हा। नान्तो न चादिर्न न च सम्प्रतिष्ठा। अत्र आरम्भे नान्तो इत्यत्र अस्ति वा न कोऽपि? अन्तः न अन्तः सवर्णदीर्घसन्धि। उत्तमम्। अन्तः विसर्गलोपः लोपः भवति वा? विसर्गस्य स्थाने ओकारः आगत्य अन्ततो गत्वा ओकारः। तर्हि अत्र सोपाने अत्र अस्ति बालो हसति। नान्तः नान्तो तावदेव। अग्रे न चादीर्न अत्र लिखामि, पुनरेकवारं चिन्तयतु तत्र किं भवति इति रूपम्। किं किं भवितुम् अर्हति? किमपि ऊहा चिन्तयतु आरम्भे। ऊहां करोतु, इत्युक्ते गेस् करोतु। च आदिः न च आदिः न, प्रायः तावदेव। किमर्थं? कथं? च आदिः सवर्णदीर्घ। उत्तमं। विसर्गसन्धि। कथं? विसर्गस्थाने रेफः किं सोपानं? द्वितीयसोपानं। किमर्थम्? आदिः अत्र विसर्गात् पूर्वम् इकारः अस्ति, इच् प्रत्याहारे। उत्तमम् उत्तमम्। चादिर्न च आदिः न। अनन्तरं च सम्प्रतिष्ठा। सम्प्रतिष्ठा समस्तपदं किल? तत्र किमपि नास्ति, सन्धि नास्ति। अग्रे अश्वत्थमेनम्। अश्वत्थम् एनम्। वर्णमेलनं केवलं। विरूढमूलं नास्ति सन्धिः। सन्धि नास्ति। असङ्गशस्त्रेण सन्धि नास्ति। किमपि सन्धि नास्ति महोदय। दृढेन चित्वा नास्ति किमपि। बहु उत्तमं, बहु उत्तमम्। अग्रे स्मिता महोदय, चतुर्थस्य। ततः पदम् अनुस्वारसन्धिः। उत्तमं। तत्परिमार्गितव्यं। किमपि नास्ति। नास्ति, अनुस्वारसन्धि वक्तुं शक्नुमः अन्ते। यस्मिन् गताः भवति वा? चिन्तयन्तु। अत्र अर्थानुगुणं न निवर्तन्ति। गताः बहुवचनमस्ति, तर्हि गताः। विसर्गस्य लोपः। न निवर्तन्ति भूयः सन्धिः नास्ति। तम् एव सन्धिः नास्ति। च आद्यं सवर्णदीर्घसन्धिः। च आद्यं वा आद्यम्? आद्यं सवर्णदीर्घ। अनन्तरं पदान्ते अनुस्वारसन्धिः। पुरुषं तत्रापि अनुस्वारसन्धिः। प्रपद्ये सन्धिः नास्ति। यतः प्रवृत्तिः प्रस्तुताः तत्र विसर्गस्य लोपः। श्रुता एव वा? प्रसृता एव। सन्धिः नास्ति। नास्ति। अत्र तमेव चाद्यं पुरुषं प्रपदे। यथा प्रवृत्तिः इत्यस्य विशेषणम् इति चिन्तयितुं शक्नुमः। तर्हि अत्र विसर्गस्य स्थाने किमपि किमर्थं न भवति? अत्र प्रायः छन्दस् कारणात्। चिन्तयन्तु, किमस्ति अत्र विसर्गात् अनन्तरं? प अस्ति। पकारः। तर्हि प कुत्र, कस्मिन् सोपाने?
प्रथमे सोपाने खर्वर्णे खर् प्रत्याहारे तत्र किं किं भवितुमर्हति तकार अस्ति तर्हि सकारः प फ भवति चेत् तत्र विकल्पमस्ति विसर्ग एव तिष्ठति नो चेत् उपद्मानीयः इति तर्हि यथा पूर्वमेव तिष्ठति तथैव अत्रापि यस्मात् अत्र पकारः अस्ति तस्मात् कारणात् विसर्गात् पूर्वं किम् अस्ति इति अस्माभिः द्रष्टव्यमेव आवश्यकता नास्ति आवश्यकं नास्ति अस्तु अग्रे अग्रे कः युबि महोदय क्षम्यताम् अत्र प्लस् युबि महोदय निर्माणमोह सन्धि नास्ति अत्र अत्र निर्माणमोहाः मोहाः लोप सन्धि विसर्गलोप विसर्गस्य लोपः आम् नित्यं तदपि नित्यं किमर्थम् अत्र जकारः अस्ति हर्ष अस्ति अनन्तरं अग्रे अग्रे जित् संग दोषाः जित न तु जित् जित् न जित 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 संग दोषा अत्र एव लोप विसर्गस्य लोप दोषाः जित संग दोषाः जित संग दोषाः जित संग दोषाः उत्तमम् तत्र विसर्गस्य लोपः अत्र विकल्पेन भवितुमर्हति सॉरी अत्र विसर्गस्य लोपः विकल्पेन भवितुमर्हति यस्मात् अत्र अकारः अस्ति पूर्वं तर्हि यथा अहं पूर्वम् उक्तवान् तादृशं विकल्पः प्रायशः न दृश्यते चितसङ्गदोषा यध्यात्मनित्याः इत्यपि भवितुमर्हति अन्ते विसर्गस्य स्थाने यकारः आगच्छति यकारस्य लोपः विकल्पेन यथा कक्षायाः आरम्भे एव अस्माभिः एकम् उदाहरणं दृष्टं खलु अपहरतज्ञानाः इति तावदेव अत्रापि अग्रिम अध्यात्मनित्याः तत्र एव सेम् अग्रे विनिवृत्तकामाः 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 उत्तमम् अग्रे नास्ति नास्ति आम् द्वन्द्वै विमुक्ताः द्वन्द्वैः विमुक्ताः उत्तमम् रेफ सन्धि सुख दुःख संज्ञैः सुख दुःख संज्ञैः सुख दुःख संज्ञैः विसर्ग रेफ अस्ति रेफ राइट गच्छन्ति अमूढाः अत्र किं भवति अत्र यणसन्धि गच्छन्ति आम् अमूढाः उत्तमम् अग्रे पदमव्ययं तत् पदमव्ययं तत् उत्तमं तर्हि अत्र विसर्गस्य किमपि न भवति किमर्थम् अग्रे सकारः खर्वर्णे खर् प्रत्याहारे तथैव अत्रापि विसर्गस्य अनन्तरम् अग्रिमः वर्णः पकारः खर् प्रत्याहारे तत्र यदि कवर्गः पवर्गस्य वर्णः अस्ति चेत् किमपि न भवति इत्युक्ते तत्र विकल्पाः सन्ति महोदय प्रश्नः वदतु तत्र निर्माणमोहः तत्र निहि मानमोहः नास्ति वा अत्र समस्तपदमस्ति एतद् अत्र समस्तपदमस्ति समस्तपदनिर्माण अवसरे तत्र निर् प्रत्याहारस्य रेफ एव निर् इत्येव उपसर्गः प्रत्याहार उपसर्गः सन्धि नास्ति अत्र निर् इत्येव
उपसर्गः तत्र निर्निस् इति द्वे उपसर्गे स्तः तेषु निर्वानिस् वा भवतु अन्ततो गत्वा निर् एव भवति निस् इति चिन्तयामः चेत् सन्धिः इति चिन्तयितुं शक्नुमः निर् इत्येव चिन्तयामः चेत् सन्धिः नास्ति एव किन्तु अत्र अस्मिन् प्रसङ्गे समस्तपदमस्ति चेत् तत्र समस्तपदनिर्माणावसरे ये सन्धयः भवन्ति तस्य विषये चिन्ता मास्तु तर्हि उपसर्गः अपि पादसंज्ञा प्राप्नोति अग्रे गुरुराज महोदय न तद् भासयते न तत् भासयते न तद् तद् तस्य त भवति तत्र तकारस्य किम् अभवत् तकारस्य दकार भवति कः सन्धिः तकारस्य दकार स्तोः स्तुनाश्चुः न न जस्तो सन्धि जस्तो भवति आम् सत्यं भवान् एव सः एव वदति कृपया जस्तो सन्धि अग्रे जस्तो भवति न तद् भासयते सूर्यो सूर्योः भवति तत्र विसर्गस्य लोपः भवति कुत्रापि प्रायः पदस्यान्ते यदि ओकारः अस्ति चेत् अस्माभिः ऊहा करणीया प्रायः अत्र विसर्गः अभवत् पूर्वं तस्य विसर्गस्य एव ओकारः इति आरम्भे चिन्तनीयम् सर्वत्र तथा नास्ति किन्तु सः प्रथमं सोपानं तत् प्रथमं सोपानम् इति चिन्तयितुं शक्नुमः सूर्यः सूर्यः अन्ते विसर्गः अत्र नकारः तर्हि अस्मिन् सोपाने पश्यतु सूर्यः नकारः सूर्यः तर्हि विसर्गस्थाने उ अकार उकारयोः मेलनेन गुणसन्धिं भूत्वा सूर्यो सूर्यो न तर्हि प्रायः पदस्य अन्ते ओकारः अस्ति चेत् सः ओकारः एतया प्रक्रियया आगतवान् इति ऊहा कर्तुं शक्नुमः स्पष्टम् अग्रे न शशाङ्को न तावदेव यद्गत्वा यद्गत्वा तत्र जष्ट्वसन्धि भूत्वा यद्गत्वा न निवर्तन्ते तत् धाम परमं मम अत्र तत्र अपि जस्तो भवति त्रिवारं जस्तसन्धिः अत्र परमम् अत्र कः सन्धिः तत्र अनुस्वारसन्धिः भवति मूलस्वारः सूत्रेण उत्तमम् उत्तमं तर्हि अग्रे आनन्दमहोदय वक्तुं शक्नोति वा द्विचक्रियायाम् अस्ति वा अद्यापि वा तर्हि सुनीता महोदय वदतु ममैवांसो ममैवांसः मम न पुनरेकवारं स्पष्टतया उच्चारणं करोतु कृपया ममैवांशो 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 सो ममः वंशः किं भवति ममः चिन्तयतु एकवारं ममैवांशो इति रूपमस्ति तर्हि अन्ते ओकारः अस्ति चेत् अस्माभिः किं चिन्तनं भवितुमर्हति अस्तु तर्हि तावत् लिखामः ममैवांशः अनन्तरम् अत्र किं पदं दृश्यते वांशः इति अस्ति चेत् अंशः इति पदं वयं जानीमः ममैव अंशः इति स्पष्टं तर्हि अत्र का सन्धिः ममैव अंशः वांशः इति अस्ति अत्र सवर्णदीर्घ तर्हि तस्मात् पूर्वम् अत्र किमस्ति पदं मध्ये ऐ अस्ति चेत् कः सन्धिः
ऐकारस्य संज्ञा का कृता अस्माभिः महर्षि पाणिनिना अष्टाध्याय्याम् वृद्धिः वृद्धिसन्धिः। वृद्धिसन्धिः उत्तमं। तर्हि अत्र वृद्धिसन्धिः, अत्र सवर्णदीर्घसन्धिः, अत्र अन्ते मम एव अंशः विसर्गसन्धिः अन्ते। विसर्गसन्धिः। सन्धित्रयमत्र त्रयं मम एव अत्र वृद्धिसन्धिः, वृद्धिसन्धि एव अंशः सवर्णदीर्घसन्धि, देन् अनन्तरं तत् चतुर्थसोपानं विसर्गसन्धि। बहु उत्तमं। हा, तर्हि अग्रे जीवः जीवलोके सन्धि अस्ति वा तत्र? जीवलोके नास्ति। नास्ति किमपि। हा, अग्रे जीवभूतः सन्धिः सनातनः। जीवभूतः नास्ति सन्धि। भूतः सनातनः। दट् इस् प्रथमसोपाने विकल्पेन द भूतः विसर्गस्य लोपः न भवति। अत्र किमर्थं सकार अस्ति? सकार अस्ति। उत्तमम्। अत्र विकल्पेन सकार भवितुम् अर्हति। जीवभूतः सनातनः इति भवितुम् अर्हति। तर्हि अत्र सनातनः। मनः दट् इस् आल्सो शकार अस्ति चेत् विसर्गस्य लोपः न भवति। न, अत्र समस्तपदमस्ति। मनःषष्ठानि इति समस्तपदम्। मनःषष्ठानि इति समस्तपदं। तत्र अस्माभिः पृथक् रूपेण न वक्तव्यम् अधुना। मनःषष्ठानि इन्द्रियाणि। सन्धिः अस्ति वा तत्र? मनःषष्ठानि इन्द्रियाणि नास्ति। चिन्तयतु। ह्रस्वम् अस्ति। मनःषष्ठानि ह्रस्वम् अस्ति। इन्द्रियाणि अत्रापि आरम्भे इकारः ह्रस्वः अस्ति। तर्हि अत्र मध्ये दीर्घ ईकारः। दिस् इस् द सवर्णदीर्घसन्धि। सवर्णदीर्घसन्धि उत्तमम्। अत्र प्रकृतिः स्थानि नास्ति। प्रकृतिस्थानि नास्ति। नास्ति विसर्ग नास्ति किमपि नास्ति। अग्रे जयकृष्ण महोदय। शरीरं यद्दवाप्नोति। शरीरम् इत्यत्र विसर्ग अनुस्वारसन्धि उत्तमम्। यद्दवाप्नोति यत् अवाप्नोति। सन्धिः झलां जषन्ति। तकारस्य दकारः भवति। जस्तु सन्धि झलां जषन्ति। बहु उत्तमम्। यच्चाप्यै उत्कामतिष् किं किं भवति अत्र? किं किम् अस्ति अत्र? यच्च आप्युक्त तावत् पदमस्ति वा? तस्य कः अर्थः? यत् च द्वित्वं भवति चकारस्य। तदेकम्। अनन्तरं कुत्रापि मध्ये यकार दृश्यते चेत् प्रायः ऊहा करणीया। यण् भवेत् वा? यण् अस्ति चेत् पूर्वं किं भवितुमर्हति? यकारः कदा आगच्छति? यण् सन्धिं कृत्वा कस्य स्थाने यकारः? इकारस्य। इकारस्य। तर्हि अत्र इकारः अस्ति चेत् किं भवति? पि। पि भूत्वा अत्र मध्ये तस्मात् पूर्वं कः वर्णः? अनन्तरं अपि। उत्तमम् उत्तमम्। तर्हि चापि। तर्हि अत्र उकार तु अस्ति एव। इकारस्य स्थाने यकार आगच्छति। तर्हि उत्क्रामति। अनन्तरं ईश्वरः। ईश्वरः किं भवति आहत्य?
के सन्धयः अत्र? प्रथमा जष्टो सन्धि न चकारस्य भवति चकारः वर्णः कीदृशः? खरि अस्ति। खरि च। तेन किं भवति? चर् भवति। तर्हि तकारस्य चर् तकारस्य चर् चकार। सत्यं, चकारस्य स्थाने चकारः। तथदधन च तकारस्य स्थाने चकारः। यच्च अत्र कः सन्धिः? सवर्णदीर्घसन्धि। सवर्णदीर्घसन्धि। अत्र यण् सन्धि। उत्तमम्। अत्र ती सवर्णदीर्घसन्धि। बहु उत्तमं। तर्हि अत्र सन्धिचतुष्टयम्। अग्रे गृहीत्वे तानि। तर्हि किम् अत्र? गृहीत्वा एतै तानि। किं भवति अत्र? गृहीत्वा एतावत्पर्यन्तं सर्वेषां वर्णानां गणना अभवत्। अनन्तरम् अन्ते अस्ति तानि। तस्मात् पूर्वं किं भवेत् अत्र मध्ये? ऐकारः। ऐकारः वा भवेत् वा एकारः वा भवेत्? एकारः। तर्हि अत्र फलितरूपे कः वर्णः नूतनः? ऐकारः। तर्हि सः कीदृशः सन्धिः? वृद्धिसन्धिः। तर्हि अत्र अस्मिन् प्रसङ्गे वृद्धिसन्धिः भवितुम् अर्हति आकार एकारयोः मेलनेन ऐकारः। तर्हि अत्र गृहीत्वा ऐकारः तानि गृहीत्वैतानि। स्पष्टम्? अग्रे संयाति। नास्ति, क्रियापदमेव, उपसर्गयुक्त क्रियापदं, सम उपसर्गयुक्त क्रियापदं। याति। वायुगन्धानिवास्यत्। वायुः गन्धान्, गन्धः, वायुः गन्धः निवास्यात्। वायुः गन्धः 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 भवति वा अत्र? गन्धान्। उत्तमं। तर्हि अत्र वायुः, क्षम्यताम्, वायुः गन्धान् अग्रे गन्धान् वास्यात्। नकारस्य अनन्तरं के वर्णाः अवशिष्टाः? गन्धान् पर्यन्तम् अस्माभिः दृष्टं। तदनन्तरं इवाशयात् इति अस्ति, किन्तु इवाशयात् इत्यस्य कोऽपि अर्थः नास्ति। इव अनन्तरम् आशयात् इति रूपम्। आशयात् इति अस्ति पदं। वायुः गन्धान् इव आशयात् इति सन्धिः। अत्र कः सन्धिः? वायुः गन्धान्। वायुः रेफः आगच्छति द्वितीयसोपाने। इच् अस्ति अत्र विसर्गात् पूर्वम्। इच् अस्ति, अनन्तरं खर् नास्ति। हश् अस्ति, तस्मात् कारणात् तावदेव। अत्र गन्धान् इव वर्णमेलनैव। अत्र इव आशयात्। अत्र अस्ति वाशयात्। इवाशयात् वर्णमेलनैव। न, अत्र अकारः अस्ति आकारः अस्ति, द्वयोः स्थाने एकमेव आकारः। सवर्णदीर्घसन्धि।
उत्तमम् उत्तमं तर्हि तावदेव अस्ति उत्तमं तर्हि सर्वैः एकैकस्य श्लोकस्य अवलोकनं कृतमस्ति के सन्धयः तत्र सन्ति इति उक्तमस्ति बहु उत्तममस्ति तर्हि अग्रिमायां कक्षायाम् एतादृशम् आरम्भे सरावं कृत्वा अन्यः किमपि कर्तुं शक्नुमः अग्रे गन्तुं सर्तुं शक्नुमः प्रश्नः अस्ति वा अन्ते कोऽपि महोदय एतादृशम् अभ्याससमये किञ्चित् छन्दस्विषयमपि पाठयतु सन्धिविषयं पूर्वं समापयामः महोदय तदनन्तरं नो चेत् बहवः विषयाः भवन्ति पदस्य अर्थः छन्दः तदपि विषयाः भवितुम् अर्हन्ति अग्रे द्रक्ष्यामः सन्धिविषये प्रश्नाः सन्ति वा न सन्ति चेत् अत्र स्थगयामः तर्हि अन्तिमा प्रार्थना विद्या महोदय करोतु कृपया ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ हरि ओम् नमः सर्वेभ्यः पुनरेकवारं पुनर्मिलामः धन्यवादः धन्यवादाः धन्यवादः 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 महोदय।